महाभोगा विश्ववेदाः स्वस्ति न चारक्षो हरिष्ठनेर्मे स्वस्ति नो बृहस्पति ददातु वयः पृथिव्यां वयो गदे गुपयो दिव्यान्तरिक्षे वयोदाः वयस्पति प्रदितः सन्तु मह्यम् विष्णोरराधमसि विष्णोः शब्देषु विष्णोः शूरसि विष्णो ध्रुवोऽसि वैष्णवसि विष्णो अग्निदेवता वादो देवता सूरजो देवता चन्द्रमा देवता वसवो देवता रुद्रा देवता दिव्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पति देवतेन्द्रो देवता वरुणो देवता ओम सद्योदातं प्रपद्यामि सद्योदाताय वे नमो नमः भवे भवेनादि भवे भविष्यवा भवद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमः रुद्राय नमः कालाय नमः कलविक्रणाय नमः बलवर्णाय नमः बलाय नमो बलप्रदाताय नमः सर्वभूतदमनाय नमः मनोदनाय नमः घोरेभ्यो घोरेभ्यः घोरघोराधरेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः पुरुषाय विद्महे महादेवाय धीमहि प्रचोदयात् ईशान सर्वविद्यानामीश्वर सर्वभूतानां ब्रह्माधिपति ब्रह्मणोऽधिपति ब्रह्मा शिवो मे अस्तु सदा शिवो नाम स्वदिति सेविता नमस्ते अस्तु मामाहि घोषे निवर्तयाम्यायुगे न्याद्याय प्रजननाय राय स्मोगाय सुरजावाय सूर्याय विश्वानि देव सवेदर दुरितानि पराशुवा ॐ द्योः शान्तिरन्तरिक्षको शान्तिः पृथिवी शान्तिरापः शान्तिरो गदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिः ब्रह्म शान्तिः सर्वगो शान्तिः शान्तिरेव शान्तिः सा मा शान्तिरेधि ॐ सर्वे खं वायखवेदानघो रसोरचम् सर्वे खं वेदानघो रसेनाभिव्यञ्जते ॐ शान्तिः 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 सुशान्तिरभवतु सर्वानिष्टशान्तिरभवतु नमस्कारो प्रियो भानु जलधारा प्रियो शिवः अलङ्कारो प्रिय कृष्ण ब्राह्मणो मोदक प्रिय महामृत्युञ्जयाय शाम्भवदा शिवाय नमः नमस्कार